उत्तिष्ठतु भूमिका, उत्तिष्ठतु, सूर्यः आगतवान् अस्ति, प्रातः अभवत्, उत्तिष्ठतु भूमिका। एकनिमेषं तिष्ठतु माताः, अहम् उत्तिष्ठामि। शुभोदयः माताः। शुभोदयः भूमिका। कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले स्थिता गौरी, प्रभाते करदर्शनम्। समुद्रवसने देवी, पर्वतस्तनमण्डले, विष्णुपत्नि नमस्तुभ्यं, पादस्पर्शं क्षमस्व मे। भो सिया, अहं कार्यालयं गच्छामि, मम स्यूतः कुत्र अस्ति? अत्रैव अस्ति महोदय, ददामि। प्रथमम् उपहारं स्वीकरोतु। अस्तु, ददातु। बहु रुचिकरः अस्ति। मातः, अहं शालां गच्छामि। पितः, अहं शालां गच्छामि। राम राम मातः, राम राम पितः। राम राम, पुनर्मिलामः। शुभोदयः छात्राः। शुभोदयः भगिनी। प्रथमं वयं प्रार्थनां कुर्मः। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णप्रिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्र धूम्रवर्णं तथाशकं, नवमं बालचन्द्रं च, दशमं तु विनायकम्, एकादशं गणपतिं, द्वादशं तु गजाननं, द्वादशैतानि नामानि, त्रिसन्यः यः पठे नरः न च विघ्नभयं तस्य, सर्वत्र विजयी भवेत्। इदानीम् अहम् उपस्थितिं स्वीकरोमि। भूमिका। अस्मि भगिनी। मोक्षः। अस्मि भगिनी। मन्वितः। अस्मि भगिनी। रुचिता। अस्मि भगिनी। लोकना। अस्मि भगिनी। मोहिता। अस्मि भगिनी। वैष्णवी। अस्मि भगिनी। यज्ञदत्तः। अस्मि भगिनी। तेजसः। सः न आगतवान् भगिनी। इदानीं वयं गतकक्षायां पठितानि सुभाषितानि स्मरामः। अस्तु भगिनी। रुचिता वदतु। पठतो नास्ति मूर्खत्वं, जपतो नास्ति पाठकं, मौनिनः कलहो नास्ति, न भयं चास्ति जाग्रतः। उत्तमम् अग्रे। वृथा वृष्टिः समुद्रेषु, वृथा तृप्तस्य भोजनं, वृथा दानं समर्थस्य, वृथा दीपो दिवापि च। उत्तमम् अग्रे। यथा देशस्तथा भाषा, यथा राजा तथा प्रजाः, यथा भूमिस्तथा तोयं, यथा बीजं तथाङ्कुरः। उत्तमम् अग्रे। उद्यमः साहसं धैर्यं, बुद्धिशक्ति पराक्रमः, शरेते यत्र वर्तन्ते तत्तदेव सहायकृत्। उत्तमं छात्राः। भगिनी, मन्वितः रुदन् अस्ति। किमर्थं मन्वितः? किमर्थं भवान् रुदन् अस्ति? मम दन्तवेदना अस्ति भगिनी। भवान् प्रातः दन्तधावनं न कृतवान् वा? न भगिनी, मम माता उक्तवती, तथापि अहं न कृतवान्। छात्राः प्रतिदिनं
द्विवारं दन्तधावनं करणीयं। प्रातः रात्रौ सम्यक् दन्तपेनकम् उपयुज्य दन्तधावनं करणीयं। दन्तानां पुरतः पृष्ठतः शुद्धीकरणं करणीयं। जिह्वायाः अपि शुद्धीकरणं करणीयं, नो चेत् दन्तवेदना भवति। अस्तु भगिनी, इतः परं वयं सर्वे सम्यक् दन्तधावनं कुर्मः। कथं दन्तधावनं करणीयम् इति एकं गीतं पाठयामि, भवन्तः सर्वे गायन्तु। दन्तधावनं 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 दन्तधावनम् उपरि अधः उपरि अधः दन्तधावनं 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 दन्तधावनम् उपरि अधः उपरि अधः दन्तधावनं दन्तधावनम् दन्तापळपळा दन्तापळपळा पळपळायते पळपळायते जिह्वाक्षालनं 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 पुरतः पृष्ठतः पुरतः पृष्ठतः जिह्वाक्षालनं जिह्वाक्षालनं जिह्वालकलकालकलकायते जिह्वालकलकालकलकायते। धन्यवादः। धन्यवादाः भगिनी। स्वागतं। राम राम। राम राम भगिनी। एतद् नाटकं कृतवन्तः बालाः यज्ञदत्तः, पावनी, सूर्यः, सिया, लोकना, मन्वितः, मोहिता, लोकना, रुचिता, निश्चया, मोक्षः च। एतस्य नाटकस्य निर्देशनं कृतवत्यः भगिन्यः रश्मि भगिनी, कुसुमा भगिनी, पूर्णिमा भगिनी च। धन्यवादाः भगिन्यः।